सत्यया श्रद्धया युक्तः तस्याराधनमीहते लभते चततह कामान मयैव विहितानि हितान सः तया श्रद्धया युक्तः तस्य आराधना इहते लभते च तथा कामान मया एव विहिता हितान् स तया श्रद्धाया युक्तः सरलया तस्याराधनमीहते युक्तः लभते च ततः कामान् लभते च ततः कामान् मय्यैव विहितान् हितान् मय्यैव विहितान् हितान् सतया श्रद्धया युक्ता स्तस्याधनमीहते सतया श्रद्धया युक्तस्तस्याराधनमीहते लभते च ततः कामान् मय्यैव विहितान् हितान् लभते च ततः कामान् मय्यैव विहितान् हितान् सतया श्रद्धया युक्ता स्तस्याधनमीहते लभते च ततः कामान् मय्यैव विहितान् हितान् स श्रद्धया युक्तस्तस्याराधनमीहते लभते च ततः कामान् मय्यैव विहितान् हिता